ఓం హరి ఓం. సర్వమాంగళ్యే శివే సర్వార్థ సాధకే శరణ్యే త్రయంబకే దేవీ నారాయణి నమోస్తుతే. మహాదేవీ చ విద్మహే కనకదుర్గీ చ ధీమహి తన్నో వారాహి ప్రచోదయాత్. శ్రీ శ్వేతవారాహి మాత దేవతాభ్యో నమో నమః. హరి ఓం. శ్రీమాత్రే నమో నమః. పలమనేరు పట్టణంలోని శ్రీ కనకదుర్గామాత ఆలయంలోని వెలసి ఉన్న కనకదుర్గా దేవి ఆలయంలో శ్రీ శ్వేతవారాహి నవరాత్రుల్లో భాగంగా 5వ రోజు గుప్త నవరాత్రులు అంటారు. ఈ రోజు శ్వేతవారాహిగా అమ్మవారు అవతారం దాల్చి భక్తులకు దర్శనం కల్పించి అనుగ్రహిస్తున్నది. కాబట్టి భక్తులందరూ కూడా అమ్మవారిని దర్శించి తీర్థ ప్రసాదాలు స్వీకరించి అమ్మవారి కృపా కటాక్షాలు పొందాల్సిందిగా మరీ మరీ మనవి చేస్తున్నాం. ఈ రోజు అమ్మవారిని దర్శించడం వల్ల జరిగే ఉపయోగాలు ఏమి అంటే, ఈ రోజు అమ్మవారి జన్మతిథి, అనగా పంచమి తిథిలో అమ్మవారు జన్మించారు. ఆషాఢ పంచమిలో అమ్మవారు జన్మించారు. కాబట్టి అమ్మవారు శ్వేతవారాహిగా ఉద్భవించారు. కాబట్టి ఈ రోజు అమ్మవారికి చాలా విశేషం. కాబట్టి ఈ రోజు భక్తులు వాళ్ళ యొక్క కోరికలను అమ్మవారికి, అంటే ఈమె రాత్రి దేవత అంటారు, కాబట్టి ఈ సాయంకాల వేళలో అమ్మవారికి పంచదీపం, అంటే ఒక ప్రమిదలో ఐదు వత్తులు వేసి ఐదు దీపాలు వెలిగే మాదిరిగా వెలిగించి అమ్మవారిని భక్తి శ్రద్ధలుగా వేడుకున్నట్టయితే అమ్మవారు వారి యొక్క ధర్మబద్ధమైన కోరికలని అతి శీఘ్రంగా నెరవేరుస్తుంది. తర్వాత అమ్మవారు వ్యవసాయ దేవత. పంటలు బాగా పండాలన్నా, తర్వాత బోరు వేసే నీళ్లు బాగా రావాలన్నా, ఎందుకంటే ఈ రోజు సోమవారం చంద్రుడికి ప్రతీక. అలాగే అమ్మవారు కూడా పంచమి తిథిలో జన్మించారు కాబట్టి, శ్వేతవారాహిగా అమ్మవారు అవతారం దాల్చారు కాబట్టి, ఈ రోజు అమ్మవారిని దర్శించి వాళ్ళ యొక్క కోరికలు, అంటే పశు సమృద్ధి కావచ్చు, పంటల వృద్ధి కావచ్చు, వ్యాపార వృద్ధి కావచ్చు, సకల అంటే సర్పదోషాలు కావచ్చు, ఇలాంటివి ఏవైనా కూడా, చర్మ వ్యాధులు, ముఖ్యంగా చెప్పుకోవాలంటే ఈ రోజు చర్మ వ్యాధులు ఉన్న వాళ్ళు ఎవరైనా సరే అమ్మవారిని దర్శించి భక్తి శ్రద్ధలుగా వేడుకొని, అమ్మవారికి ముడుపు కట్టుకొని అమ్మవారిని గన వేడుకున్నట్టయితే వాళ్ళ యొక్క రోగాలు, తర్వాత అలాంటివన్నీ కూడా నయమయ్యి అమ్మవారు అనుగ్రహిస్తారు. కాబట్టి భక్తులకందరికీ మరీ మరీ చెప్తున్నది ఏమంటే, అమ్మవారిని దర్శించండి, సకల శుభాలు పొందండి. శుభం భూయాత్. सर्वभूतहितप्रदायिनि नमः, श्रद्धायिनि नमः, विमदे नमः, शिवायिनि नमः, परमात्मकायिनि नमः, वादिनि नमः, पद्मलयायिनि नमः, पद्माय नमः, सुजाय नमः, स्वाहाय नमः, स्वाहरायिनि नमः, शुद्धायिनि नमः, विमलायिनि नमः, विश्वजनन्ये नमः, दुष्टायिनि नमः, दरिद्रनाशिनि नमः, नवग्रहनायिनि नमः, सर्वरोगनिवारिणि नमः, धन्वन्तरमूर्ति नमः, महिषासुरमर्दिनि नमः, मोहनरूपिणि नमः, मजगजवाहिनि नमः, पद्मन्ये नमः, पद्मगन्धिन्ये नमः, पुण्यगन्धिन्ये नमः, शुक्रहन्ये नमः, प्रभातमुखन्ये नमः, प्रभवे नमः, चन्द्रण्ये नमः, चन्द्रभुजन्ये नमः, चन्द्रसहोदरिण्ये नमः, इन्दिराय नमः, इन्द्रशीतलाय नमः, नित्यपुष्टाय नमः, बिम्बरन्ये नमः, आदित्याय नमः, दिव्याय नमः, नित्य नमः, लोकशोकविनाशिन्ये नमः, धर्मनिलयाय नमः, धर्मसंस्थापनार्थाय नमः, श्री महावाराहि मातदेवताभ्यो नमः, श्री श्वेतवाराहि मातदेवताभ्यो नमः। शुक्रेतो प्रसन्नो भव, शिरासन प्रसीद प्रसीद प्रसीद। ఓం హిరణ్యపాత్రం మదవ్య పూర్ణం దదాతి మదవ్యోషానేతి ఏకదా బ్రాహ్మణోపహారతి ఏకదైవ యజమానాయిష్టేనో దదాతి। వేదోదక కర్పూర నీరాజనం దర్శయామి, రక్షాం ధారయామి, నమస్కరోమి। శ్రీ శ్వేతవారాహి మాతదేవతాభ్యో నమో నమః। సుప్రీతోత్తరమో వరదో భవ, సుముఖో భవ, సుప్రసన్నో భవ, శిరాసన ప్రసీద ప్రసీద ప్రసీద। అనేక కోటి ప్రార్థనా నమస్కారం సమర్పయామి, రక్షాం ధారయామి, నమస్కరోమి। విద్మహే కనకదుర్గే చ ధీమహి తన్నో వారాహి ప్రచోదయాత్। శ్రీ మహావారాహి మాతదేవతాభ్యో నమః। మహామంగళ నీరాజనం దర్శయామి, రక్షాం ధారయామి, నమస్కరోమి। సర్వో జనాः భవంతు, శాంతి శాంతి। ఆయురారోగ్య। आयुरारोग्यैश्वर्य अभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्बलसिद्ध्यर्थं नवग्रहदोषपरिहारार्थं पुत्रपौत्राभिवृद्ध्यर्थं नानाविध सौभाग्यसिद्ध्यर्थम् इष्टदेवतप्रीत्यर्थं चराचरजीवकोटिक्षेमार्थम् आपदो नाशय नाशय संपदो वर्धय वर्धय दीर्घायुष्मन्तं च गुरुगुरुं श्री श्वेतवाराहि माता कृपा कटाक्ष फलसिद्धिरस्तु मनोवाञ्छा फलसिद्धिरस्तु तदास्तु। ॐ वाराहिदेव्ये नमः। ॐ वाक्कालिने नमः। दण्डवालिने नमः। शिशुमालायिने नमः। शिशुरक्षकायिने नमः। ॐ प्रकृते नमः। विकृते नमः। विद्यायिने नमः। सर्वभूतहितप्रदायिने नमः। श्रद्धायिने नमः। विपदे नमः। शिरवायिने नमः। परमात्मकायिने नमः। वाचिने नमः। पद्मलयायिने नमः। पद्माय नमः। सुजाय नमः। स्वाहाय नमः। स्वाहदायिने नमः। शुद्धायिने नमः। विमलायिने नमः। विश्वजनन्ये नमः। दुष्टायिने नमः। दरिद्रनाशिने नमः। नवग्रहनायकने नमः। सर्वरोगनिवारिणे नमः। तन्मन्त्रमूर्ते नमः। महिषासुरमर्दिने नमः। मोहनरूपिणे नमः। मदगजवाहिने नमः। पद्मन्ये नमः। पद्मगन्धिन्ये नमः। पुण्यगन्धिन्ये नमः। प्रहण्ये नमः। प्रसादमुखन्ये नमः। प्रभवे नमः। चन्द्रन्ये नमः। चन्द्रभुजन्ये नमः। चन्द्रसहोदरिण्ये नमः। इन्दिरायिने नमः। इन्द्रवितरायिने नमः। नित्यपुष्टायिने नमः। विवरण्ये नमः। आदित्यायिने नमः। दिव्यायिने नमः। दीप्ते नमः। लोकशोकविनाशन्ये नमः। धर्मनिलयायिने नमः। धर्मसंस्थापनार्थायिने नमः। श्री श्वेतवाराहि मातदेवताभ्यो नमः। अष्टोत्तर परिमल पत्र पुष्पार्यं समर्पयामि। पुष्पै पूजयामि। महादेवी च विद्महे कनकदुर्गी च धीमहि तन्नो वाराहि प्रचोदयात्। श्री श्वेतवाराहि मातदेवताभ्यो नमः। सुप्रीतो शुक्रवरणो वरदो भव सुमुखो भव सुप्रसन्नो भव शिरासन प्रसीद प्रसीद प्रसीद। अनेक कोटि प्रार्थना नमस्कारं समर्पयामि। सर्वो जनाय सुखिनो भवन्तु। शान्ति शान्ति शान्तिः। ॐ हिरण्यपात्रं मदव्य पूर्णं दधाति मदव्योशानेति एकदा ब्राह्मण उपहारति एकदैव यजमान आयुस्तेजो ददाति। वेदोदक कर्पूर नीराजनं दर्शयामि। रक्षां धारयामि। नमस्करोमि। ॐ श्री श्वेतवाराहि मातदेवताभ्यो नमः। अत्यन्त अनुकूल फल सिद्धिरस्तु मनोवा Wala.